श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीमहागणाधिपतये नमः। अस्य श्रीऋणहर्तृगणपतिस्तोत्रमन्त्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः। श्रीऋणहर्तृगणपतिदेवता गौं बीजम् गं शक्तिः गों कीलकम् सकलऋणनाशने विनियोगः। श्रीगणेशऋणम् छन्दिवरेण्यम् हुं नमः फट् करहृदयादिन्यासः। ध्यानम् सिन्धूरवर्णम् द्विभुजम् गणेशम् लम्बोदरम् पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानम् सिद्धैर्युतम् तम् प्रणमामि देवम्। स्तोत्रम् सृष्ट्याधो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। त्रिपुरस्य वधात् पूर्वम् शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। हिरण्यकश्यपादीनाम् वदार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। तारकस्य वधात् पूर्वम् कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। भास्करेण गणेशो हि पूजितश्च सुसिद्धये सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। शशिनाकान्तिवृद्ध्यर्थम् पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। पालनय च तपसाम् विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशम् करोतु मे। इदम् ऋणहरम् स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारम् पठेन्नित्यम् वर्षमेकम् समाहितः। दारिद्र्यम् दारुणम् त्यक्त्वा कुबेरसमताम् व्रजेत् पठन्तोऽयम् महामन्त्रः सार्धपञ्चदशाक्षरः। श्रीगणेशम् ऋणम् छन्दिवरेण्यम् हुं नमः फट् इमम् मन्त्रम् पठेदन्ते ततश्च शुचिभावनः। श्रीगणेशम् ऋणम् छन्दिवरेण्यम् हुं नमः फट् इमम् मन्त्रम् पठेदन्ते ततश्च शुचिभावनः। 21 पुरश्चरणमीरितम् सहस्रवर्तनसम्यक् षण्मासम् प्रियताम् व्रजेत्। बृहस्पतिनमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितः। लक्षमावर्तनात् सम्यग्वाञ्छितम् फलमाप्नुयात्। भूतप्रेतपिशाचानाम् नाशनम् स्मृतिमात्रतः। इति श्रीकृष्णयामलतन्त्रे उमामहेश्वरसंवादे ऋणहर्तृगणेशस्तोत्रम् समाप्तम्।